ನಾರಾಯಣೀಯಂ ಅಧ್ಯಾಯ 4 ದ್ವಿತೀಯಸ್ಕಂಧಪರಿಚ್ಛೇದಃ ಅಷ್ಟಾಂಗಯೋಗವರ್ಣನಂ ಯೋಗಸಿದ್ಧಿವರ್ಣನಂ ಚ ರಥೋದ್ಧತ. ಕಲ್ಯತಾಂ ಮಮ ಕುರುಷ್ವ ತಾವತೀಂ ಕಲ್ಯತೆ ಭವದುಪಾಸನಂ ಯಯಾ ಸ್ಪಷ್ಟಮಷ್ಟವಿಧಯೋಗಚರ್ಯಯಾ पुष्टया श्रुतवतुष्टिमाप्नुयां सम्भवाय नमः. ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः भावनाय नमः. तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः भर्त्रे नमः. अस्फुटे वपुषि ते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः प्रभवाय नमः. विस्फुटावयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः प्रभवे नमः. ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि ते बभासते ईश्वराय नमः. तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरथ परिच्युता वारभेमहि च धारणाधिकं स्वयंभुवे नमः. इत्थमभ्यसननिर्भरोल्लसत्वत्परात्म सुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् शम्भवे नमः. त्वत्समाधिविजये तु यः पुनर्मङ्क्षु मोक्षरसिकक्रमेण वा योगवश्यमनिलं चडाश्रयैरुन्नय त्यज सुषुम्नया शनैः आदित्याय नमः. लिङ्गदेहमपि सन्त्यजन्नतो नीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव तरणैर्निरीयते पुष्कराक्षाय नमः. अग्निवासरवलक्ष्यपक्षगैरुत्तरायण जुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमथ पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्ता तां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महोनिलव्योम हत्प्रकृतिसप्तकावृतिः तदात्मकतया दिशं सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्त मनिलेश पाहि माम्. इति सपञ्चकं चतुर्थदशकं समाप्तम्. नारायण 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 नारायण। नारायण नारायण।